ॐ श्री महागणपतये नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। भाग्यसूक्तम्। ॐ प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं पूषणं ब्रह्मणस्पतिं प्रातः सोममुत रुद्रगुं कुवेम प्रातजितगुं भगमुग्रकुवेम वयं पुत्रमदिधेर्यो विदत्ता आदशित्यमन्यमानस्तुरचित्राजाचित्यं भगं भक्षीत्याह भगप्रणेतर्भग सत्यराधो भग प्रणो जनय गोभिरश्वैर्भग प्रणृभिर्ध्रुवन्तस्याम उदेतानि भगवन्तस्यामोदप्रपित्वा उदमध्ये अन्ना आम् उदोदितामघवन् सूर्यस्य वयं देवानागुं सुमतौ स्याम भग एव भगवागुम् अस्तु देवास्तेन वयं भगवन्तस्याम तन्त्वा भग सर्व इजोहमीमि सनो भगपुरयेता भवेग समत्वरायोषशो नमन्तदधिग्रावेव शुचये पदाय अर्वाचीनं वसुविधं भगन्नो रथमिवाश्वा वाजीन आवगन्तो अश्वावते गोमते न उषासो वीरवति सदमुच्यन्तु भद्राः त्रिदन्तुगाना विश्वतः प्रपीना यूयं पात स्वस्तिभिः सदा नग यो मा आग्ने भागिनगुं शन्तमदा भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। ॐ शान्ति शान्ति शान्तिः। हरिः ओं श्री गुरुभ्यो नमः। हरिः ओम्।